हयग्रीव हयग्रीव हयग्रीवेति वादिनम्। नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत्। तस्य निस्सरते वाणी जह्नुकन्याप्रवाहवत्। हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः। विशोभते च वैकुण्ठकवाटोद्घाटनक्षमः। श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं। वादिराजयति प्रोक्तं पठतां सम्पदां पदम्। इति श्रीवादिराजयति विरचितं हयग्रीवसम्पदास्तोत्रम्।